श्रीगुरुभ्यो नमः हरि ओं ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयम् अष्टमं दशकम् प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनम् प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते प्रामे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिञ्चक्रे पूर्वकल्पोपमानम् पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनीर्बहुशो निनाय नित्यसौ त्वयि निलेय समं स्वसृष्टैः नै नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहुर्मख कृत्यतुल्यां पुनः पुन पुनरहमुख कृत्यतुल्याम् सृष्टिम् करोत्यनुदिनम् स भवत्प्रसादात् प्राग्रामकल्पजनुषाम् च परायुषाम् तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः <coughs> पञ्चाशब्दमधुना स्ववयोर्थरूपम् एकम् परार्धमतिवृत्त्य हि सौ तत्रान्त्यरात्रिजनितान् कथयामि पुमन् पश्चादिनावतरिणि पश्चादिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च समीयुः तदेकमाणार्म तदे तदेदमीकार्नवमा सर्विश्वम्‌ तवै भवेशे पनीराजीशे शे जलै कशे शे भुवनिस्मशे शे आनंदसांद्रानुभवस्वरूपा स्वयोगनित्था परिमुत्रितात्मा प्रलयावसाने प्रभो धैत्या दिशता किलादाओ वया प्रसु तम परिशुक्त शक्ति व्रजे न तत्रा किल जीव धामना <coughs> चतुर्युगानाच सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाक्य शक्ति प्रथम प्रबुद्धा प्राबोधयत्वांग किल विश्वनाथ विभुत्य चत्वं विभुत्य जलगर्भशाईन विलोक्य लोकान अखिला प्रलीना सूक्षात्मतया निजात स्थितु विश्व तथा दृष्टि <coughs> ततस्वी दईनाभिध्रा उद उदंचितं किंचन पदार्थमाला पदार्थमालाेप कुलायमानं तते तदं पोरु तदेततं पोरुह कुत्मलन्ते कलेबरातोय पथे प्ररूठं बहिर्नरीतम परितस्पुरद्विहि स्वधामपिर्वांत मलन्ण्याक्रंतत संपुल्लनीत्रे संपुल्लपत्रे नितराविचित्रे तस्मिन् भवद्धीर्यधृते सरोजे स पद्मजन्मा विधिरा विरासीत् स्वयम् प्रबुद्धा किलवेदराशीः किल <coughs> वेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्तमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिम् निरुन्धिवातालय वासविष्णो अथ श्रीमन्नारा इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरोमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनं स्थिथस्

विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् कयेश कमलोदरे महति निः सहायोऽ्यहम् हुतस्वदि हुतस्विदिदमम्बुजम् समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणम् सम्भवेत् इति इति स्म कृति निश्चयः स खलु स्वयोगबलवित्तया समव समवरूढवान् प्रौढतीः <coughs> त्वदीयमतिमोहनन् न तु कलेबरन् दृष्टवान् विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्यकमलोदरे सुखनिषण्ण एकाग्रदीः समाधि बलमाधते भव भवदनुग्रह काग्रह वह भव, भवदनुग्रहै पाग्रही शतेन पत्विरवत्सरै दृट समाध बन्धोलसत् प्रबोध विश, विशदीकृत सकलु भ पत्मिनी संभवः अदृष्ट चरम अद्भुतं तव हि रूपम व्यचष्ट परतुष्ट भुजगभोगभाकाश्रयम् किरीटमुकुटोलसत्कटकहारकेयूरयु मणिस्फुरति मेखलम् सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभम् गलतलोलसत्कौस्तुभम् वपुस्तदैभावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदुमपैषि पदुमपैषि तिष्ठ्यादृशोः कुरुष्वतीयमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णितस्वगुणमंहि मा पाहि माम् प्लभस्वभुवनत्रयैरचनदक्षतामक्षताम् गृहाणमधुनुग्रहम् कुरुतपश्च भूयो विधे भक्तिरत्युत्कुटे प्रत्युत्खटेत्युदीर्यकिरमाततासंवेधसं शतं कृतपास्ततः सखलु वि दिव्यवन् दिव्यसंवत्सरान् अवाप्य च तपो बलम् मतिबलं च पूर्वाधिकम् उदीक्ष किल कम्पितम् पयसि पङ्कजं वायुना भवत् फल विजृंभित पवन पात सीपीतवान तवैव कृपया पुनः सरसिजेन तेनैव प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा प्रजा निर्मितौ तथा विध कृपा भरो गुरु मरुत्पुरादीश्वर त्वमाशु परिपाहि मां इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनम् नाम नवमं दशकं नवमम् दशकम् समाप्तम् नारायणाखिलगुरोमस्ते नाराय अथ दशमं दशकम् सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्तिथबलोथ अंो जो निरस किल जीव देहाूरह माया तथा जाति मनुष्य निवहानी तेवेदा मिथ्याग्रहा मतिग विगोपीति अखान वृत्ति पंच विधांसृष्ट्वाद तमस पदार्थ विदु पिथा नदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्जमनसा सनकम् सनन्दम् भूयः सनातनमुनि च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणी तावत्प्रकोपमुदितम् प्रतिरुन्थतोऽस्य तो जनिमृडो भवदेकदेशः नामानि मे तु च चा, चहाविरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशाहवयतया च विभिन्नरूपम् रुद्रौ विथाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्न प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयथाकृतिरुक्रस् रुद्रसङ्गप्सम्पूर्यमाण भुवनत्रयभीतचेताः मा प्रजासृज तपश्चर मङ्गलाय त्यात्या चष्टतङ्ग तस्याथ सर्गरसिकस्य मरी चिरत्रिहि तत्रागिरः कृतमुनि कृतमुनि पुलह पुलस्यह अंगादजायत प्रकुश्च वसिष्ठ दक्षौ श्री नारदश्च भगवन भवदं कृतासः धर्मादिकान वाणी विदाय पितिरंग विदिरंग, विदिरंग गजसङ्कुलो भूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तपोक्तमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाश्च दुराननोऽसौ पुत्रेषु तेषु विनिधाय स सर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत जानन्नुपायमथ देहमजो विपच्य त्रिपुंसभावम अभजन्मनु तद्वधूभ्यां तत, ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविंद मारुत पुरेश निरुंधिरोगान इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनम् नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो नारायणाखिलगुरो अथ एकादशं दशकं सनकादीना वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनम् हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनम् च क्रमेण सर्गे परिबद्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकम् प्रपेदिरेमारुतमन्दिरेश मनोज्ञने श्रेयकाननाद्यै श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तम् भवतो निकेतम् मुनीश्वराप्रापुरतीतकक्ष्याः भवद्भवद्वितृक्षून् भवनौ विविक्षून द्वास्थौ जयस्तान् विजयोऽप्यरुन्थाम् तेषाम् च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकान् उचितप्रचेष्टौ कष्टौ युवान्तैत्यगतिम् भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर् हरिस्मृतिर्नोऽस्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष र्पितचारुबाहुः आनन्दमूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्शदौतौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात कृपन्यगादीय

निजवासनान्थौ तयोर्हिरण्याक्षमहासुरेन्द्रः प्रणाय धावन्नव नववाप्तवैरी भवत्प्रियाङ्क्ष्माम् सलिले निमज्ज्य प्रचारगर्वाद् विनदन् गदावान् ततो जलेशात्सदृशम् भवन्तम् निशम्य बभ्रामगवेषयस्त्वाम् भक्तैकदृश्यस्य कृपा निधे त्वम् निरुन्धिरोगान् मरुतालयेश इति श्रीमन्नारायणीये सनकादीना वैकुण्ठप्रवेशवर्णनम् जयविजयशापवर्णनम् हिरण्यकशिपु चेति एकादशम् दशकम् समाप्तम् नारायणाखिलगुरो ना भगवन् नमस्ते नारायणाखिलगुरो ना भगवन् अथ द्वादशम दशकं पराहावतार वर्णनं भूमियुत्थरण वर्णनं च स्वायंभुवो मनोरथो जनसर्गशीलः त्रिश्वामहीम समये सलीलेनि मग्नां षष्टारमाप शरणं भवथं कृसेवा मुनिजनैः सह सत्यलोके कष्टम् प्रजा सृजति मय्यव निर्निमग्ना स्थानम् सरोज भवकल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयम्भूः अम्भोरुहाक्षतवपादयुगौ व्यचिन्त्य जलमह न्यपिबम् पुरस्तात् अद्यापि मज्जति मही किमहम् करोमि इत्थङ्ख्रियुगलम् शरणै यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत् पतितः पुरस्तात् भूयोतकुम्पि सदृशः समजृम्भथास्त्वम् अभ्रे तथाविथमुदीक्ष्य भवन्तमुच्चैः विस्मेरतान् विथिरगात् सहसूनुभिस्वैः कोसावचिन्त्यरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धाथरि शैलमात्रः सद्यो भवन् किल जगर्जित तन्ते निनादमुपकर्ण्य त्यस्य स्थित्ठाश्च मुनयो मनुगुरभवन्तं तत स्तोत्रहर्षुलमना तो परिनद्य भूयः तोयाशयौ विपुलमूर्तिरवार प्रबतरस्वं ऊर्ध्वप्रसारी परिथूम्र विधूतरो मां प्रौच्छित्तवालधीरवा मुखकोरकोणह तूर्नप्रदीन जलद परिघूर्न दक्षिणा शिशिरयन् शिशिरयन्नवतेरिथत्वम् अन्तर्जलं तदनुसङ्कुलनक्रचक्रम् राम्यत्तिमिङ्गिलकुलम् कलुषोर्मिमालम् आविष्यभीषणरबेण रसातलस्थान् आकम्पयन् वसुमतीमघवेशयस्त्वम् दृष्ट्वाथ थ दैत्यहतकेन रसातलन्ते रसातलान्ते संवेशिताञ्झटिति कूटकिटिर्विपो त्वम् आपातुकान विगणय्य सुरारिकेटान् <coughs> सुरारिखेटान् तंष्टाङ्कुरेण वसुथा मतथा सलीलम् अप्युत्तरनथतरान् दशनाग्रलग्नमुस्ताङ्गुराङ्कित धिकपिवरात्मा उत्थूतघोरसलिलाचल ढेरुतञ्जन् क्रीडा वराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनम् भूम्युद्धरणवर्णनञ्चेति द्वादशम् दशकम् समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ त्रयोदशं दशकम् हिरण्याक्षम् तावद्वरद भवदन्वेषणपरम् तरन्तौ सावर्ते पयसि निज जङ्खापरिमिते भवद्भक्तो गत्वा कपटपटु धीर्नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दम् स्तवबलम् समायाविष्णुर्हरति भवदीया वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तम् सम्प्राप्पद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृगि मृग इति ससन्तम् बहुतरैः इति दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वे नमः सा पयोधावादाय पृथवितौ गदापानौ दैत्येत्वमपि हि गृहीतोन्नत गदः युद्धेन क्रीडन् घटघटरबोत दुष्टवियता <coughs> प्रणालो कौत्सुक्यान् मिलति सुरसङ्ख्ये द्रुतममुम् निरुन्द्या सन्ध्याथ प्रथममिति धात्रा जगदिशे गदोन्मर्ते तस्मिं स्तव गदायाथिभुव गदा घाता भूमौ झटिति पिता पति महो मृदुस्मेरा मृदुस्मेरास्वंथनुजकुलमूलन जनम महाचक्रम स्मृत्वा करभुवि तथानु रुरुचिशे ततशूलंकाल प्रतिमरुषितैके विसृजति त्वैच्छिन्दत् येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु पितुदं स्वाम् समतनोद्गलन् माये माया स्वै किल जगन्मोहनकरीः भवक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विदितगनरोशान्त मनसं

ृदयाः मुनीन्द्रासान्द्राभिस्तुतनुचिछन्दो रोम स्वपि कुशगणश्चक्षुषि कृतं कृतं चतुर्होतारों क्रौसृगपि वदने ग्रहा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यम् सम्प्राप्त सुखर सुकरसविहारी मधुरिपो निरुन्ध्यारुगं मे सकलमपि वातालयपते <coughs> इति श्रीमन्नारायणीये हिरण्याक्षवथवर्णनम् नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अच अच्छा, अठ चतुर्द चतुर्दशम दशकम् कपिलोपाख्यानम समनस्व्रततावकाङ्ख्रीयुक्मः समनुपङ्कजसंभवाङ्ख जन्मा निजमन्तरमन्तरायीनं चरितं ते कथयन् सुखन्निनाय समये खलु तत्र कर्तमाख्यः दृहिणच्छाय भवस्तदीयवाचा वाचा दृथसर्गरसोनिसर्गरम्यम् भगवं स्वामयुतं समासि <coughs> असितोल्लसिता नौ विभो त्वम् वपुराभिस्पुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीन् दयितान्न वापि पुत्रीः कपिलम् च सुतम् स्वमेव पश्चात् निर्गतो समनुषतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात्कर्दममागति प्रतीक्षम् मनुनोपहृताञ्च देवहूर्तिम् तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्याम् दृढ दृढशुश्रूषणया तथौ प्रसादम्

वनयान समुत्यतोपिका ताग्रतक्रित बचन नोत्सुको न्यावाचित निजबर्त्रगिरा भवन निशेवा निरताया मतर देव देवहूत्याम कपिलस्तवा परमात्म मजायताजनानाम प्रथाईश्यन वनमेयुषि कद्दमे प्रसन्ने मत सर्वस्वमुपादिशञ्जनन्यै कपिलात्मकवायुमन्दिरे च त्वरितम् परिपाहि मां कतौखात् इति श्रीमन्नारायणीये कपिलोपाख्यानम् नाम चतुर्दशम् दशकं समाप्तम् नारायणाखिलगुरो भगवन् ारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चदशं दशकम् कपिलोपदेशः मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता स्वमृतकृतुपरुन्धे भक्तियोगस्तसक्तिम् महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुऋतित्वन् देवहुप्यैन्य प्रकृतिमहदहङ्काराश्च पात्राश्च भूतान्यपि हृदपि दशाक्षी ऊरुषः पञ्चविंशः इति विदितविभागो उच्यते सौ प्रकृत्या कपिलतनुऋतित्वं देवहुप्यैन्यगादीः प्रकृतिगतगुणौखैर्दाच्यते यं यदि तु सजति तस्यां तत्कुणास्तम् भजेरन् मदनु, मदनु भजन, मद, भजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरति त्वन् देवहूत्यैन्यगादी विमलमतिरुपातैरासनाद्यैर्मतङ्गम् गरुडसमतिरूढम् दिव्यभूषायुदाङ्कम् रुचितुलिततमालम् शीलयितानुवेलम् कपिलतनुरृतित्वन्द मम गुणगणलीला कीर्त्यनाद्यैः मैसुरसरितोखप्रत्यचित्तानुवृत्तिः भवति परमभक्तिस्साहि मृत्योर्विजेत्री कपिलतनुरुति त्वन् देवहुत्यै न गादीः अहह बहुलहिंसा सञ्चितार्थैकुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनामय्य भक्तः कपिलतनुरुति त्वन् जातबोधोऽप्यकाण्डे प्रसवकलितबोधः कीडयोल्लङ्घ्यबाल्यम् पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरृतित्वन् देवहूत्यैन्यगादीः पितृसुरणगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाधोपगामी वैनिहितमकामं कर्म तूथक्पथार्थम् कपिलतनुरति त्वन् देवहूत्यैन्य इति सुविधितवेद्या देव हे देवहूर्तिम् कृतनुतिमनुगृह्य त्वम् गतो योगसङ्ख्यैः विमलमतिरतासौ भक्तियोगेन मुक्ता

श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते